श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये पाण्डवराज्यलाभो नाम अष्टाविंशोऽध्यायः। प्रभातायान्तु शर्वर्यां गुरुपुत्रानुमोदितः शल्यं सेनापतिं कृत्वा योद्धुं दुर्योधनोऽभ्ययात्। तमभ्ययुः पाण्डवाश्च हृष्टा युद्धाय दंशिताः। तत्रासीत् सुमहद्युद्धं पाण्डवानां परैः सह। अग्रे भीमः पाण्डवानां मध्ये राजा युधिष्ठिरः। पृष्ठे गाण्डीवधन्वासीद्वासुदेवाभिरक्षितः। चक्ररक्षौ यमौ राज्ञो धृष्टद्युम्नश्च सात्यकिः। नृपस्य पार्श्वयोरास्तामग्रेण्येषां गुरोः सुतः। मध्ये शल्यः पृष्ठतो भूद्भ्रातृभिश्च सुयोधनः। चक्ररक्षौ तु शल्यस्य शकुनिस्तत्सुतस्तथा। तत्राभवन्महद्युद्धं भीमस्य द्रौणिना सह। राज्ञः शल्येन च तथा घोररूपं भयानकम्। तत्र नातिप्रयत्नेन द्रौणिर्भीमेन सायकैः। विरथीकृतस्तथा धर्मसूनुः शल्येन तत्क्षणात्। आससाद तदा शल्यं कपिप्रवरकेतनः। तयोरासीन्महद्युद्धमद्भुतं रोमहर्षणम्। रथमन्यं समास्थाय द्रौणिर्भीमं समभ्ययात्। दुर्योधनश्च भीमस्य शरैरावारयद्दिशः। तावुभौ शरवर्षेण वारयामास मारुतिः। ताभ्यां तस्याभवद्युद्धं सुघोरमतिमानुषम्। दुर्योधनस्यावरजान् द्रौपदेयायुयुत्सुना। शिखण्ड्याद्यैर्मातुलैश्च सह सर्वाण्यवारयन्। सह देवस्तु शकुनिमुलूकन्नकुलस्तदा। धृष्टद्युम्नश्च हार्दिक्यं सात्यकिः कृपमेव च। तेषां तदभवद्युद्धं चित्रं लघु च सुष्ठु च। शल्यस्तु शरसङ्घातैः पार्थस्यावारयद्दिशः। सोऽपि विव्याधविशिखैः शल्यमाहवशोभिनम्। तयोः सुसममेवासीच्चिरं देवासुरोपमम्। ततः शरं वज्रनिभं मद्रराजः समाददे। तेन विव्याधबीभत्सुं हृदये समुमोह च। उपलभ्य पुनः संज्ञां वासविः शत्रुतापनः। चिच्छेदकार्मुकं संख्ये मद्रराजस्य धीमतः। सोऽन्यत्कार्मुकमादाय मुमोचास्त्राणि फल्गुने। सौरं याम्यं च पार्जन्यं तान्यैन्द्रेण जघानसः। पुनर्न्यकृन्तच्चापमिन्द्रसूनुरमर्षितः। शल्यो गदां समादाय चिक्षेपार्जुनवक्षसि। तदा मुमोह बीभत्सुस्तत उच्चुक्रुशुः परे। प्राप्य संज्ञां पुनः पार्थः शल्यं विव्याधवक्षसि। स विह्वलितसर्वाङ्गः शिश्रिये ध्वजमुत्तमम्। समाश्वस्तः पुनर्बाणं यमदण्डनिभं रणे। मुमोच पार्थस्य स च निर्बिभेदस्तनान्तरम्। तेन विह्वलितः पार्थो ध्वजयष्टिं समाश्रितः। समाश्वस्तः प्रचिच्छेदमद्रराजस्य कार्मुकम्। तदान्यं रथमास्थाय धर्मराजः शरोत्तमैः। चतुर्भिश्चतुरो वाहाञ्छल्यस्य निजघानः। शल्योऽन्यं रथमास्थाय सर्वांस्ताञ्छरवृष्टिभिः। छादयामास राजानं विरथं च चकारः। निहत्याश्वान् सात्यकेश्च धृष्टद्युम्नस्य चाभिभूः। चापे छित्त्वा च यमयोर्दध्मौ शङ्खं महास्वनम्। ततस्तु शल्यं समुदीर्यमाणं दृष्ट्वा रणे भीमसेनस्तरस्वी। न्यवारयद्बाणवरैरनेकैश्चकार चैनं विरथं क्षणेन।
आस्थाय चान्यं रथमापतन्तं पुनश्च शल्यं भृशमेव मर्मसु निर्भिद्य बाणैर्विरथं चकार पुनस्तृतीयं रथमारुरोज आत्तान्यायुधान्यस्य भीमः सर्वाणि चिच्छेद बिभेद चास्य मर्माणि बाणैर्नितरां पुनश्च समुष्टिमुद्यम्य जगामधर्मजम् तं भीमभिन्नमर्माणं विवर्माणं निरायुधम् श्वासमात्रावशिष्टं च मरणायैव केवलम् आत्मानमभिगच्छन्तं दृष्ट्वान्यं रथमास्थितः हन्तु कामो रणे वीरममोघां शक्तिमाददे दिव्यास्त्रैरभिसंयोज्यतां तदा धर्मनन्दनः सत्यधर्मफलैश्चैव चिक्षेपास्य हृदि त्वरन् स भिन्नहृदयो भूमौ पपाताभिमुखो नृपम् सत्यधर्मरतः शल्य इन्द्रस्यातिथितामगात् मद्रराजे हते वीरे सुशर्मार्जुनमभ्ययात् संशप्तकावशिष्टैस्तमनयन्मृत्यवेऽर्जुनः दुर्योधनस्यावरजानवशिष्टान् वृकोदरः सर्वान् जघानसेनाञ्च निःशेषामकरोद्रणे उलूकं सहदेवोऽथ शकुनिं चातिपापिनम् जघानद्रौणिहार्दिक्यकृपान् भीमार्जुनौ ततः बहुशो विरथीकृत्य पीडयित्वा पुनः पुनः द्रावयामास तुस्ते तु भीषिता विविशुर्वनम् शैनेयेन गृहीतोऽथ सञ्जयोऽनन्तशक्तिना व्यासेन मोचितोऽथैकः पार्थान् दुर्योधनोऽभ्यगात् तेषामभूत्तस्य च घोररूपं युद्धं स बाणैर्बहुशोऽर्जुनं च चकारमूर्च्छाभिगतं युधिष्ठिरं यमावयत्नाद्विरथांश्चकार तं भीमसेनो विरथं चकार गजं समारुह्य पुनः समभ्ययात् पुनश्च शैनेयशिखण्डिपार्षतान् यमौ नृपं च व्यदधान्निरायुधान् गजे च भीमेन शरैर्निपातिते समारुहद्वाजिवरं सुनिर्भयः स तेन च प्रासकरोरणेरिहा चचारशैनैयमताडयच्च मुमोहतेनाभियतः स सात्यकिर्यमावपिप्रासनिपीडितौ रथे निषीदतुर्धर्मसुतं प्रयान्तं समीक्ष्य भीमोऽस्य जघानवाजिनम् प्रासे निकृत्ते च वृकोदरेण विवाहनः सोऽपि ययौ सुयोधनः आदाय गुरुवीं च गदां प्रयातो द्वैपायनस्योरुसरो विवेश एवमक्षौहिणी षट्वं भीमेन निहतं रणे पञ्चपार्थेन निहता अर्धं कालिङ्गकानृते एकादशाक्षौहिणीभ्यः शिष्टमन्यैर्निसूदितम् अक्षौहिणी चतुष्कं च पार्थानां द्रौणिना हतम् अन्यैरन्याः समस्तैश्च द्रोणकर्णमहाव्रताः दुर्योधनो भौमसूनुः प्रायः सेनाहनः क्रमात् जयं लब्ध्वा न दत्सूच्यैः पाण्डवेषु महात्मसु दुर्योधनो जलस्तम्भं कृत्वा मन्त्राञ्जजापः मन्त्रादूर्वाससा दत्तामृतसञ्जीवनप्रदाः जले स्थित्वा जपन् सप्तदिनैः सर्वान्मृतानपि उद्धरेद्धार्तराष्ट्रोऽयं स्युरवध्याश्च ते पुनः इति विद्याबलन्तस्य ज्ञात्वा पाण्डुसुतास्ततः अन्विषन्तः शुश्रुवुश्च व्याधेभ्यस्तञ्जले स्थितम् आगच्छं च ततस्तत्र पुरस्कृत्य जनार्दनम् तदा जलात् समुन्मज्य त्रिभिर्द्रौणिपुरःसरैः मन्त्रयन्तं स्म ददृशुस्तान् दृष्ट्वा ते प्रदुद्रुवुः युधिष्ठिरः सुपरुषैर्वाक्यैरेनमथाह्वयत् अमर्षितोऽसौ धृतराष्ट्रपुत्रश्वसंस्तदा दण्डहतो यथा हि उवाच शाठ्यात् तपसे वनाय यायां भवाञ्छासतु सर्वपृथ्वीम् तमाह धर्मजो राजा यस्त्वं कृष्णे समागते सूच्यग्रवेधितां पृथ्वीं दातुं नैच्छः कथं पुनः
घातयित्वा सर्वपृथ्वीं भीष्मद्रोणमुखानपि दातुमिच्छसि सर्वाञ्च पृथ्वीन्नाद्य वयं पुनः आहत्वा प्रतिगृह्णीम एहि युद्धे स्थिरो भव न कुरूणा कुले जातस्त्वं यो भीतो ह्यपो विषः इत्यादिरूक्षवचनं श्रुत्वा दुर्योधनो रुषा जलस्तम्भात् समुत्तस्थौ श्वसन्नाशी विषो यथा उवाच चैक एवाहमकिरीटो विवर्मकः भवन्तो बहवो वर्मशिरस्त्राणयुता अपि यद्येवमपि मे युद्धं भवद्भिर्मन्यसे समम् सर्वैरेकेन वा युद्धं करिष्ये न च भीर्मम इत्युक्त आह धर्मात्मा वर्माद्यं च ददामि ते वुणीष्व प्रतियोद्धारं पञ्चानां यन्त्वमिच्छसि हत्वैकं भुङ्क्ष्व राज्यं त्वमन्येयामवनं वयं हते वा त्वयि तेनैव भुञ्जीमश्चाखिलां भुवम् आधत्स्व चायुधं येन जेतुमिच्छसि शात्रवान् इत्युक्त ऊचेन हि दुर्बलैरहं योत्स्ये चतुर्भिर्भवदर्जुनादिभिः भीमेन योत्स्ये गदया सदा हि मे प्रिया गदा नान्यदथायुधं स्पृशे श्रुत्वास्य वाक्यं रभसा वृकोदरो गदान् तदाध्यर्धभराधिकां मुदा राज्ञो गदायाः प्रतिगृह्य वीरः समुत्थितो युद्धमनाः समुन्नदन् अथाह नारायण आदिदेवो युधिष्ठिरं कष्टमिदं कृतं त्वया न ह्येष राजा गदयारणे चरन् शक्यो विजेतुन्निखिलैः सुरासुरैः स्वनिश्चयाद्वश्चतुरो निहन्यात् सहार्जुनान् भीमसेनः कथञ्चित् हन्तैनमाजौ न हि भीमतुल्यो बले क्वचिद्धार्तराष्ट्रः कृती च उरु भीमेन भेत्तव्यौ प्रतिज्ञां रक्षता रिपोः नाभेरधस्ताद्धननञ्जना आहुर्गदामृधे अधर्म इति तत्कृष्णो लोकनिन्दानिवृत्तये आपद्धर्मं दर्शयितुं किञ्चिद्व्याजेन संयुतः भीमो हन्याद्धार्तराष्ट्रमित्यूचे यद्यपि स्फुटम् अव्याजेनापि शक्तोऽसौ बलं निस्सीममाह च आह शिक्षामप्यनूनां यत्नं दुर्योधनेऽधिकम् न हि भीमोऽतिप्रयत्नं कुर्यादिति गुणो ह्ययम् प्रतिज्ञापालनं धर्मो दुष्टेषु च विशेषतः इति धर्मरहस्यं तु वित्तः कृष्णवृकोदरौ नान्यस्ततो लोकनिन्दां व्यपनेतुमुभावपि अनापद्यापदिव च दर्शयेताञ्जनस्य तु ततो भीमः सर्वलोकस्य धर्मं प्रकाशयन् वाक्यमिदं जगाद ऊरू तवाहं हि यथा प्रतिज्ञं भेत्स्यामि नैवात्र विचारणीयम् इति ब्रुवन्तं प्रससार चाजौ दुर्योधनस्तत्र बभूव युद्धम् भीमस्तदाग्रप्रकृतिं विधित्सुर्मन्दः स आजौ व्यचरज्जनार्थे दर्शयन्तौ गदामार्गं चित्रन्तौ प्रविचेरतुः बलभद्रोऽप्याजगाम तदातौ प्रतिवारितुम् वारितावपि तेनोभौ नैव युद्धं विमुञ्चताम् ततो ददर्श तद्युद्धं मानितः कृष्णपूर्वकैः तौ शिक्षाबलसंयुक्तौ मण्डलानि विचेरतुः तत्र भीमं वञ्चयितुं धार्तराष्ट्रशिरः क्षितौ व्यधादुच्छ्रितसक्थीकस्तदा कृष्णाभ्यनुज्ञया पृष्ठमूले हनद्भीमो भिन्नसक्थिश्च सोपतत् प्रतिज्ञापालनार्थाय नाभेर्नोपर्यधस्तदा गदायुद्धस्य मर्यादां यशश्चाप्यभिरक्षितुम् नाधस्तान्मध्य एवासौ निजघ्ने तं वृकोदरः एवं प्रतिज्ञायुग्मार्थं भग्नसक्थियुगं रणे द्यूते कृष्णन्निधेहीति यदवादीत्सु योधनः तत्प्रतिज्ञानुसारेण भीमो मूर्धानमक्रमीत् वृषभं समानानाम् इति सूक्तं ददर्श च
तेषां पुण्यानि विद्याश्च समादायैव सर्वशः तांश्चकारतमो गन्तॄंस्तस्य मूर्ध्नि पदाक्रमत् स्मारयामास कर्माणि यानि तस्य कृतानि च पुनः पुनश्च तद्वीक्ष्य चुक्रोधमुसलायुधः चुक्रोशनैव धर्मोऽयमित्यसावूर्ध्वबाहुकः पुनः क्रोधातितां राक्ष आदाय मुसलं हलम् अभिदुद्राव भीमन् तन्न चचालवृकोदरः अभये संस्थिते भीमे रामं जग्राह केशवः आह धर्मेण निहतो भीमेनायं सुयोधनः न मण्डलेऽभिसारे वा नापसारे च नाभितः अधो हन्याद्वञ्चयन्तमधो हत्वा न दुष्यति कृता प्रतिज्ञा च वृकोदरेण भेत्स्ये तवोरु इति युक्तिपूर्वकम् संश्रावयानेन तदेष धर्मतो जघान दुर्योधनमग्र्यकर्मा वासुदेववचः श्रुत्वा धर्मच्छलमिति ब्रुवन् रौहिणेयो जगामाशु स्वपुरीमेव सानुगः तस्मिन् गते वासुदेवं समपृच्छद्युधिष्ठिरः धर्मोऽयमथवा धर्म इति तं प्राह केशवः न साक्षाद्धर्मतो वध्यायेतु पापतमानराः देवैर्हि वञ्चयित्वैव हताः पूर्वं सुरारयः अतोऽयमप्यधर्मेण हतो नात्रास्ति दूषणम् भीष्मद्रोणौ च कर्णश्च यदैवोपाधिना हताः को नु दुर्योधने पापे हते दोषः कथञ्चन प्रतिज्ञापालनायापि बिभेदोरुवृकोदरः धर्मतश्च प्रतिज्ञेयं कृतानेनानुरूपतः लोकतोऽपि न धर्मस्य हानिरत्र कथञ्चन ये भीमस्या प्रभावज्ञा आपद्धर्मं च मन्वते अवध्यत्वे शिववराद् गदाशिक्षा बलादपि जरासन्धोपमो यस्माद्धर्तराष्ट्रः सुविश्रुतः तस्मात् सद्धर्म एवायं भीमचीर्ण इति ब्रुवन् अपि संशयिनन् चक्रे धर्मराजन् जगत्पतिः भूभारक्षतिजो धर्मो मच्छुश्रूषात्मकश्च यः भीमस्यैव भवेत् सम्यगिति बुद्ध्या परः प्रभुः स्वेनैव बलभद्राय जनाय च पुनः पुनः श्रुत्वाप्युक्तन्न तत्याज संशयं धर्मजो यतः ततोऽप्यसंशयं कृष्णो न चकार युधिष्ठिरम् इति यद्वक्ष्यति पुनर्निश्चयार्थोऽर्जुनाय च पुनः पुनर्धर्मत एव भीमो जघान राजानमिति ब्रुवन्तम् जगादकृष्णं स्फुरिताधरोष्ठः क्रोधात् सुपापो धृतराष्ट्रसूनुः त्वयैव पापे निहिता हि पार्थाः पापाधिकस्त्वं हि सदैक एव इत्यूचिवांसं प्रजगादकृष्णो न त्वत्समः पापतमः कदाचित् भीष्मादिहत्यापि तवैव पापं यदन्वयुस्त्वामपि पापनिश्चयम् पापं च पापानुगतं च हत्वा कथञ्चनाप्यस्ति न चैव पापम् न पाण्डवेष्वस्ति ततो हि किञ्चित् पापं प्रयत्नाच्च निसर्गतोऽपि गुणाधिकास्ते मदुपाश्रयाच्च को नाम तेष्वण्वपि पापमाह निसर्गतः पापतमस्त्वमन्यान् धर्मस्थितान् पापपथे निधाय स्वयं च पापे निरतः सदैव पापात् सुपापां गतिमेव यासि इति ब्रुवन्तं पुनराह कृष्णं दुर्योधनः पापकृतां प्रधानः स्वन्तोत्तमो नामक एव मत्तः को नाम दोषोऽस्ति मया कृतोऽत्र इष्टं च यज्ञैश्चरितं च पूर्तैः पदं रिपूणान् निहितं च मूर्ध्नि मृत्युश्च सङ्ग्रामशिरस्य वाप्तो रणोन्मुखेनैव मया किमन्यत् इष्टा भोगा मया भुक्ताः प्राप्ता च परमा गतिः दुःखिनो दुःखमाप्स्यन्ति पार्थास्ते कूटयोधिनः चन्द्रसूर्यनिभैः शूरैर्धार्मिकैः सद्भिरुज्झिता
केवला रत्नहीनेयं पाण्डवैर्भुज्यतां मही इत्युक्तवत्येव नृपे सुरेशैः प्रसूनवृष्टिर्विहिता पपात तामेव बुद्धिं धृतराष्ट्रसूनोः कृत्वा दृढां पातयितुं तमोऽन्धे सम्भावयत आत्मानं वासुदेवं विनिन्दतः तत्परांश्च कथन्न स्यात्तमोऽन्ते च विशेषतः यदैकैकमलं तत्र दुःखाधिक्यं समुच्चयात् इति तत्कारयित्वेष आहमोघन्तवाखिलम् नृशंसस्य कृतघ्नस्य गुणवद्वेषिणः सदा यदि धर्मफलं ध्वान्तं सूर्यवत् स्यात् प्रकाशकम् वदन् पुनः पुनरिदं धर्मतो हत इत्यपि क्षपयामास भगवान् जने निजजनेष्टदः प्रख्यापिते वासुदेवेन धर्मे सतां सर्वेषां हृद्यमासीत् समस्तम् हतं च धर्मेण नृपं व्यजानन् पापोऽयमित्येव विनिश्चितार्थाः युधिष्ठिरोपापदर्शी सदैव ससंशयो भूत्सुमनोऽभिवृष्ट्या स्नेहाद्रौणिः सञ्जयो रौहिणेयो दौर्योधनात् पापमित्येव चूचुः ततः कृष्णः पाण्डुपाञ्चालकैस्तैर्भृशन्नदद्भिर्हृषितैः समेतः ययौ विरिञ्चेश सुरेन्द्रमुख्यैः सम्पूजितस्तैश्चरणाङ्गणात् स्मयन् ततः श्रुत्वा सञ्जयाद्दुःखतप्तं सम्बोधयिष्यन् पितरं युयुत्सुः कृष्णस्य राज्ञश्च मतेऽनुयातो जगामचान्वेव जनार्दनश्च धर्मयुक्तैश्च तत्त्वार्थैर्लोकवृत्तानुदर्शकैः वाक्यैराजानमाश्वास्य प्रायात् पार्थान् पुनर्हरिः कालानुसारतो देवांश्चोपसंहर्तुमच्युतः ययौ स पार्थशैनेयः कुरूणां शिबिरन्निशि तदैव हार्दिक्यकृपान्वितो याद्दुयोधनं द्रौणिरमुं शयानम् प्रभग्नसख्यं श्वसृगालभूतैः सम्भक्ष्यमाणं ददृशे श्वसन्तम् स दुःखशोकाभिहतो विनिन्द्य पार्थान्मया भूप किमत्र कार्यम् इत्याह निष्पाण्डवतां कुरुष्वेत्यमुं व्यधात्पां स्वभिषेकिणं नृपः उच्छिद्य सन्ततिं पाण्डोः कृत्वा स्वक्षेत्रसन्ततिं तया भूरक्षणहृदा सोऽभिषिक्तस्तथेत्यगात् स कृष्णभीमपार्थानां भयादेव पुनर्वनं कृपसा त्वतसंयुक्तो विवेशगहनं रथी तस्य चिन्तयतो द्रोणवधं दुर्योधनस्य च नागान्निद्रानिशीथे च ध्वांक्षान्यग्रोधवासिनः हतान् सुबहुसाहस्रानेकेनातिबलेन तु कौशिकेन निरीक्ष्यैव प्राहतौ कृपसात्वतौ निदर्शनेन ह्येतेन प्रेरितः परमात्मना यामि पाण्डुसुतान् हन्तुमित्युक्त्वा रुरुहे रथम् निवारितोऽपि ताभ्यां सप्राद्रवच्छिबिरं प्रति अनुजग्मतुस्तावपि तं शिबिरद्वारि चैक्षत उग्ररूपधरं रुद्रं स्वकीयान् तनुमेव सह परीतं वासुदेवेन बहुकोटिस्वरूपिणा दृष्ट्वैव वासुदेवं तमत्र सद्गौतमीसुतः वासुदेवाज्ञयैवात्र स्वात्मनापि सदाशिवः अयुध्यदग्रसच्चाशु द्रौणेः सर्वायुधान्यपि अचिन्त्या हरिशक्तिर्हि दृश्यन्तेऽत्महनोऽपि हि अतस्तया प्रेरितेन स्वात्मनैवाखिलेष्वपि आयुधेषु निगीर्णेषु द्रौणिर्यज्ञं तु मानसम् चक्रेत्मानं पशुं कृत्वा स्वात्मस्थायैव विष्णवे यज्ञतुष्टेन हरिणा प्रेरितः शङ्करः स्वयम् आत्मने द्रोणपुत्राय ददौ सर्वायुधानि च उवाच चाहमादिष्टो विष्णुना प्रभविष्णुना अरक्षं पार्थशिबिरमियन्तं कालमेव तु तदिच्छयैव निर्दिष्टो दास्ये मार्गं तवाद्य च
आयुधानि च सर्वाणि हन्तुं सर्वाणि माञ्जनान् इत्युदीर्य प्रदायाशु सर्वा हेतिर्वृषध्वजः इत्युक्त्वा प्रविवेशान्तर्धन्वी खड्गीकृतान्तवत् पारावताश्वं सतदाशयानमुपेत्य पद्भ्यां समताडयच्च वक्षस्य सा ववदद्वीतनिद्रो जाने भवन्तं हि गुरोस्तनूजम् समुत्थितं माञ्जहि शस्त्रपाणिं शस्त्रेण वीरोऽसि स वीरधर्मः लोकाश्च मे सन्त्वथ शस्त्रपूता इति ब्रुवाणं सरुषा जगाद न सन्ति हि ब्रह्महणां सुलोका विशेषतश्चैव गुरुद्रुहां पुनः न धर्मयुद्धेन वधार्हकाश्च ये त्वद्विधाः पापतमाः सुपाप अवश्यभाविनं मृत्युं धृष्टद्युम्नो विचिन्त्यतम् तूष्णीं बभूव स्वप्नेऽपि नित्यं पश्यति तां मृतिम् द्रौणीं च कालरात्रिं च द्रोणपातादनन्तरम् विशसन्तं कृशन्तीं च स्वप्ने पश्यति पार्श्वतः समाक्षिपद्रोणसुतोऽस्य कंठे निबध्यमौर्वीन् धनुषोऽप्युरस्थः ममन्थकृच्छ्रेण विहाय देहं ययौ निजं स्थानमसौ च वह्निः ततः शिखण्डिनं हत्वा युधामन्युत्तमौजसौ जनमे जयं च पाञ्चालीसुतानभिययौ ज्वलन् तैरुत्थितैरस्य मानश्शरैः खड्गेन जघ्निवान् सर्वान् सव्यापसव्येन तथान्यान् पाण्डवात्मजान् ऋतयेकं भैमसेनिं काशिराजात्मजात्मजम् तन्तदान्तर्हितः शर्वः कैलासमनयत्क्षणात् स शर्वत्रातनामासीदतस्तत्रैव सोऽवसत् पुरार्थितः स्वदौहित्रस्यामरत्वाय शङ्करः काशिराजेन तेनासौ जुगोपैनं कृपायुतः वासुदेवमतं ज्ञात्वा साम्राज्याय परीक्षितः वारयामास भूलोकन्नैव याहीत्यमुं शिवः सामान्यतो पाण्डवाय द्रौणिनाप्यभिसन्धितम् चेकितानादिकांश्चैव जघानान्यान् स सर्वशः स चेदि पाञ्चालकरूषकाशीनन्याश्च सर्वान् विनिहत्य वीरः शिशूं स्त्रियश्चैव निहन्तुमुग्रः प्राज्वालयत्तच्छिबिरं समन्तात् जिजीविषूंस्तत्र पलायमानान् द्वारिस्थितो गौतमसात्वतौ च निजघ्नतुः सर्वतः पार्षतस्य सूतस्त्वेकः शेषितो दैवयोगात् खड्गेन प्रहृतं दृष्ट्वा हार्दिक्येन पपातः भूमौ प्रागेव संस्पर्शान्न ज्ञातस्तमसा मुना अन्यासक्ते समुत्थाय प्राद्रवद्यत्र पार्षती तस्या अकथयत् सर्वं सा भीमा याह दुःखिता प्राद्रवद्रथमारुह्य स धन्वी गौतमी सुतम् तदन्तरे द्रौणिरपि प्रयातः कृष्णासुतानां मुदितः शिरांसि आदाय हार्दिक्यकृपानुयातो दुर्योधनं सन्निकृष्टप्रयाणम् दृष्ट्वा तदुक्तं च निशम्य पापस्तुष्टो त्यजत्साध्वितिदेहमाशु भीमार्जुनाभ्यामथ केशवाच्च भीताः पृथक् द्रौणिमुखाः प्रयाताः तत्रैकलन्द्रोणसुतं रथेन यान्तं रथी मारुतिरन्वधावत् तमाद्रवन्तं प्रसमीक्ष्य भीतः पराद्रवद्द्रौणिरभिद्रुताश्वैः आद्रवन्तं पुनर्दृष्ट्वा भीमन् द्रोणात्मजोरुषा आवृत्य युध्यन् विजितोऽस्त्रं ब्रह्मशिर आददे एतस्मिन्नन्तरे कृष्णो धर्मजेनार्जुनेन च तत्रागमत्तदस्त्रं च भीमं चाव्यर्थतान्नयन् अवध्यो भीमसेनस्तदस्त्रं चामोघमेव यत् विष्णुनैवोभयं यस्मात् कृप्तं भीमोऽस्त्रमेव तत् गायत्री तत्र मन्त्रो यद्ब्रह्मा तद्ध्यानदेवता ध्येयो नारायणो देवो जगत्प्रसविता स्वयम् ऊचे च पार्थयोः कृष्णो यत्कृतं द्रौणिना पुरा
स्वायुधानां व्याचनं चाप्यशक्तेन तदुद्धृतौ पृष्टेनोक्तं त्वया हीनां कृत्वा दुर्योधनाय गां दातुं तदायुधं मेद्येत्येव मुक्तेऽत्मनोदितम् तदस्त्रं प्रज्वलद्दृष्ट्वा पाण्डवत्वविधित्सया धरायां द्रौणिना मुक्तं कृष्णेन प्रेरितोऽर्जुनः स्वस्त्यस्तु द्रोणपुत्राय भूतेभ्यो मह्यमेव च इति ब्रुवंस्तदेवास्त्रमस्त्रशान्त्यै व्यसर्जयत् अनस्त्रज्ञेषु मुक्तं तद्धन्यादस्त्रमुचं यतः गुरुभक्त्या ततो द्रोणे स्वस्त्यस्त्वित्याह वासविः तदस्त्रयोस्तु संयोगे भूतानां संहृतिर्भवेत् भूतानां स्वस्तिरप्यत्र काङ्क्षिता करुणात्मना तथाप्यस्त्रद्वयं युक्तं भूतानां नाशकृद्ध्रुवम् तस्मान्निवारयन् योगं तयोर्मध्ये भवत्क्षणात् निस्सीमशक्तिः परमः कृष्णः सत्यवतीसुतः संस्थाप्यास्त्रद्वयं दूरे तावाह पुरुषोत्तमः सन्ति ह्यस्त्रविदः पूर्वं प्रायश्चैतन्न तैः कृतम् लोकोपद्रवकृत्कर्म सन्तः कुर्युः कथं क्वचित् इत्युक्तो फल्गुनः प्राह मया मुक्तं महापदी शान्त्यर्थमेव च विभो क्षन्तव्यं भवता ततः द्रौणिरप्येवमेवाहतौ वेदपतिरब्रवीत् निवर्त्यतामस्त्रमिति शक्रसूनुस्तथाकरोत् निवर्तनाप्रभुं द्रौणिं वासुदेवोऽभ्यभाषत क्षत्रतेजा ब्रह्मचारी कौमारादपि पाण्डवः निवर्तने ततः शक्तो नायन्द्रोणात्मजोऽपि सन् अब्रह्मचर्यादित्युक्ते व्यासो द्रौणिमभाषत निवर्तनासमर्थस्त्वं देहि नैसर्गिकं मणिं जितः प्रागेव भीमेन भीमायैव महाप्रभम् अपि केवलया वाचा पार्थेभ्योऽस्त्रं निवर्तय इत्युक्तो मूर्धजं रत्नं जरामरणनाशनं क्षुत्रच्छ्रमापहं दिव्यं गन्धध्वान्तहरं शुभम् अस्त्रादिति ततो वेदभर्ता वासविमब्रवीत् तातमुक्तं द्रौणिनापि त्वमेवास्त्रं निवर्तय इत्युक्तस्तं प्रणम्याशु सञ्जहारार्जुनोऽपि तत् यादवेशोऽथ गौतम्याः सुतमाहैकसन्ततेः वाचा निवर्तयास्त्रं त्वमित्युक्ते द्रौणिरब्रवीत् पक्षपातादिच्छसि त्वं भागिने यस्य सन्ततिम् तत्रैव पातयाम्यस्त्रमुत्तरागर्भकृन्तने वासुदेवः पुनः प्राह यदि हन्तव्य एव ते गर्भस्तथापि नैवास्त्रं पातयास्मिन् कथञ्चन अभिमन्योर्मृतस्यैव देहे पातयमानद एवं त्वदस्त्रनिहतं गर्भमुज्जीवयाम्यहम् पातये गर्भ एवाहमित्यूचे गौतमीसुतः अथाह वासुदेवस्तमीषत्क्रुद्ध इव प्रभुः दुर्मते पश्य मे वीर्यं यत्ते शक्यं कुरुष्व तत् उज्जीवयाम्यहं गर्भं यततः शक्तितोऽपि ते सन्ततिर्वर्षसाहस्रं पाण्डवानां भवेद्भुवि मत्पालितान्न कश्चित्तान् तावद्धन्तुं क्षमः क्वचित् जानामि ते मतिं दुष्टान् जिघांसोः पार्थसन्ततिम् चिकीर्षोर्धार्तराष्ट्रस्य तन्तुं भूयः सुदुष्करम् मदाज्ञया सा विफला भवित्री वाञ्छा मुमुक्षोर्विमुखस्य विष्णोः यथैव तेनैव नराधिरूढो गम्यस्तव स्यान्न च भूमिभागः दुर्गन्धयुक्तो व्रणसञ्चिताङ्गः सदाचरस्या विपिनेषु मन्दः यावद्भुवि स्यादिह पार्थतन्तुर्व्यासोऽपि तं प्राह तथेति देवः रूपद्वयेनापि हरेस्तथोक्तो जगादकालीतनयं सकृष्णम्
त्वया सह स्यान्मम सङ्गमो विभो यथेष्टतः स्यान्न च मेऽत्र विघ्नः। इत्युक्त ओमिति प्राह भगवान् बादरायणः। तं प्रणम्य ययौ सोऽपि स्वप्नदृष्टमनुस्मरन्। स्वप्ने हि द्रौपदेयानां वधो दृष्टोत्मना निशि। अर्जुनेन प्रतिज्ञातं द्रौपद्यै स्ववधं प्रति। निबध्यानयनं चैव तेनैव शिबिरं प्रति। मुञ्चेति द्रौपदी वाक्यन्नेति भीमवचस्तथा। कृष्णवाक्यान् मणिं हृत्वा देशान् निर्यापणं तथा। इत्यादि स्वप्नदृष्टं यत्प्रायः सत्यमभूदिति। स कृष्णोक्तमपि प्राप्य बादरायणशिष्यताम्। प्राप्योत्तरद्वापरे च वेदान् संविभजिष्यति। ततः सप्तर्षिर्भूत्वा पाराशर्यप्रसादतः। एकीभावं स्वरूपेण यास्यत्यच्युतनिष्ठया। कृपोऽथ पाण्डवान् प्राप्य गौरवात् पूजितश्च तैः। अभूदाचार्य एवासौ राज्ञान् तत्तन्तुभाविनाम्। बादरायणशिष्यत्वं पुनः प्राप्य भजन्नमुम्। साकं स्वभागिने येन भाव्येको मुनिसप्तके। कृतवर्मा द्वारवतीं ययौ कृष्णानुमोदितः। कृष्णायै तं मणिं दत्त्वा भीमस्तां पर्यसान्त्वयत्। विकोपा भीमवाक्येन राज्ञे सा च मणिं ददौ। राजार्हे च मणौ दत्ते मह्यं भीमेन लौकिकाः। स्त्रीपक्षपातं राजा च शङ्केयुर्मारुतेरिति। मणिं राज्ञे ददौ कृष्णा भर्तृप्रियहिते रता। सोऽप्याबध्यमणिं मूर्ध्निरेजे राजा गवामिव। वेदेश्वरेणापि यदुत्तमेन कृष्णेन युक्तास्तत आशुपार्थाः। ययुः स भार्या निजराजधानीं हत्वेव सन्तोऽन्तररीन् स्वराज्यम्। युधिष्ठिरस्यानुविचित्रवीर्यसुतस्य पादावभिवन्दमानम्। आकृष्य भीमं परमेश्वरो यो मया कृतिं धात्पुरतो नृपस्य। भीमाकृतिं तां स सुयोधनेन कारयितामभ्यसने गदायाः। आश्लिष्य चूर्णीकृतवानसृग्वमह्नातात भीमेति वदन् पपात। तमाह कृष्णो न हतोऽद्य भीमो न च त्वयान्यैरपि शक्यतेऽसौ। हन्तुं स्वबुद्धिः प्रथिता त्वयाद्य पापाहिते बुद्धिरद्यापि राजन्। स्वबुद्धिदोषादतिपापशीलपुत्राख्यपापानि विवर्धयित्वा। नीतो वशन्तैः फलमद्य भुञ्जन्न क्रोधितुं चार्हसि भीमसेने। इत्युक्तो शान्तबुद्ध्यैव राज्ञा हूतो वृकोदरः। अभ्यवन्दत तत्पादावनुजाद्याश्च तस्य ये। वज्राच्च दृढदेहत्वादविकारे वृकोदरे। न दोषो विवृतोऽस्य स्यादिति कृष्णेन वञ्चितः। कुलनाशकरः पापः शापयोग्यस्तव ह्यहम्। इत्युक्त्वैव प्रणमतो गान्धारी सुपदाङ्गुलीः। ददर्श धर्मराजस्य पट्टान्तेन प्रकोपिता। तस्याः क्रोधाग्निनिर्दग्धनखः सकुनखोऽभवत्। वन्दमानं पुनर्भीममाह सा क्रोधविह्वला। अधर्मतः कथं भीमसुतं मे त्वन्निजघ्निवान्। इत्युक्ते स्याः शमयितुं क्रोधमग्रे वृकोदरः। प्राह न प्राणसन्देहे पापं स्यात् पापिनो वधे। इत्युक्त्वा तां पुनः प्राह प्रतिज्ञाहानिमन्तरा। न मेऽस्ति प्राणसन्देह इति जानन् वृकोदरः। यथा प्रतिज्ञं भ्रातृव्यान् रणे मम निजघ्नुषः। को धर्मः क्षत्रजातेस्तु तद्धानौ जीवनं हि। पापानशुद्धधर्मेण हन्तव्या इति च श्रुतिः। अन्यवत्पापहननं पापायेत्याह हि श्रुतिः। अतोऽसुरान्नैकृतिकान् निकृत्याघ्नन्ति देवताः। निकृत्या निकृतिं हन्यान्निकृत्या नैव धार्मिकान्।
इति श्रुतिर्हि परमा पठ्यते पैङ्गिभिः सदा इत्युक्ता तं पुनः प्राह कथन्ते नरशोणितम् पीतन्नरेणैव सता न पीतमिति सोऽब्रवीत् दन्तान्तरन्न मे प्रापशोणितं त्वत्सुतस्य तत् प्रतिज्ञापालनायापि प्रतिकर्तुं च तत्कृतम् भीषणाय च शत्रूणां पीतवच्च प्रदर्शितम् वेददृष्टश्च धर्मोऽयमतिपापजनं प्रति इत्युक्तो वाचनैवान्धद्वयस्यास्य वृकोदर घ्नता पुत्रशतं यष्टिमात्रं चोर्वरितं त्वया तामाह भीमः पापिष्ठावधयोग्यापराधिनः सर्वे हता इति पुनः साहाय्येनाकृतस्तव अपराधः स एकोऽपि किन्नास्तीत्यवदत्सताम् सर्वैः समेतैः कृष्णस्य बन्धनाय विनिश्चितम् अन्यानि च सुपापानि कृतान्यत्र पुरापि च वासुदेवं सभासंस्थं ब्रुवाणं धर्मसंहितं पुनः पुनरवज्ञाय यान्तं दुर्योधनं बहिः सर्वेऽन्वगच्छन्नित्यादीन्यभिप्रेत्य वृकोदरः नैकोऽप्यनपराधी मे स्वयं ताननुशिक्षितुम् असमर्था मयि क्रोधं किं करोषि निरर्थकम् इत्युक्ता सा भवत्तूष्णीं क्रमात् सर्वैश्च पाण्डवैः वन्दिता व्यासवाक्याच्च किञ्चिच्छान्ताथ सा भवत् तस्यायाश्च स्नुषाः सर्वास्ताभिः सह पुरस्कृताम् कृत्वा तं धृतराष्ट्रं च विदुरादींश्च सर्वशः कृष्णाभ्यां च ययुस्तत्र गान्धार्यास्तपसो बलम् जानन् पाण्डवरक्षार्थं चिकीर्षुस्तत्तपोऽव्ययम् वेदेश्वरो ददौ चक्षुर्दिव्यं सत्यवती सुतः तेन दृष्ट्वा प्रेतदेहान् सर्वांस्तत्र समाकुला शशापयादवेशानं त्वयास्मत्कुलनाशनम् यत्कृतं तत्तव कुलं गच्छत्वन्योन्यतः क्षयम् इत्युक्तो भगवान् कृष्णः स्वचिकीर्षितमेव तत् अस्त्वेवमित्याह विभुरेश्वरोऽप्यन्यथा कृतौ तेन तस्यास्तपो नष्टं हीनासातो हि भर्तृतः नाशयेद्धि स्वयं विष्णुः स्वयोग्यादधिकान् गुणान् तताश्लिष्य भर्तॄणां देहान् प्ररुदती स्त्रियः सर्वा दुर्योधनादीनां दर्शयामास केशवः कृष्णायै सा च तं देवमस्तुवत्पूर्णषड्गुणम् सूतैः पञ्चभिरेव स्वैः सरस्वत्यां प्रचिक्षिपुः स्नेहान्नृपो यमौ च स्वान्नाजौ तस्मिन्ययोजयन् शवाः प्रायो बहुत्वेन तत्र तत्रैव संस्थिताः ततो ददत्सु पानीयं गङ्गायां स्वजनस्य तु पृथाकर्णाय दत्तेति पार्थानाहाग्रजं च तम् ततो हाहेति विलपन् राजा परमदुःखितः शशाप सर्वनारीणां गुह्यं हृदि न तिष्ठतु हा मातस्तव धृत्यैव वयं सर्वे भृशं हताः ज्येष्ठं पितृसमं हत्वा प्रतिपत्स्याम कां गतिम् एवं वदन्तं कौन्तेयं वासुदेवः स नारदः शमयामास सद्वाक्यैर्गुणान् कर्णस्य चाब्रवीत् ततस्ते प्रेतकार्याणि चक्रुः सर्वेऽपि सर्वशः सर्वेषामधिराज्ये च स्थितो भूत्पाण्डवाग्रजः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये पाण्डवराज्यलाभो नाम 28 श्रीमध्वेषार्पणमस्तु।